श्रीमद्भागवत महापुराणं चतुर्थस्कन्धः अथ तृतीयोऽध्यायः நான்காவது ஸ்கந்தம் மூன்றாவது அத்தியாயம். தந்தையின் வேள்வியை காண விரும்பிய சதிதேவி பரமனை வேண்டுதல். மைத்ரேய உவாச்ச சதா வித்விஷதோரேவம் காலோ வைத்ரியமானயோः जामातुष्वसुरस्यापि सुमहान् अतिचक्रमे यदाभिषिक्तो दक्षस्तु ब्रह्मणा परमेष्ठिना प्रजापतीनां सर्वेषामाधिपत्ये स्मयोऽभवत् इष्ट्वा सवाजपेयेन ब्रह्मिष्टान् अभिभूय च बृहस्पतिसवं नाम समारेभे क्रतूत्तमं तस्मिन् ब्रह्मर्षयः सर्वे देवर्षि पितृदेवताः आसन् कृतस्वस्त्ययनास्तत्पत्न्यश्च सभर्तृकाः तदुपश्रुत्य नभसि केचराणां प्रजल्पतां सती दाक्षायणी देवी पितुर्यज्ञमहोत्सवं व्रजन्ती सर्वतो दिग्भ्य उपदेववरस्त्रियः विमानयाना सप्रेष्ठा निष्ककण्ठी सुवाससः दृष्ट्वा स्वनिलयाभ्यासे लोलाक्षीर्मृष्टकुण्डलाः पतिं भूतपतिं देवम् औत्सुक्यात् अभ्यभाषत सत्युवाच प्रजापतेस्ते श्वशुरस्य साम्प्रतं निर्यापितो यज्ञमहोत्सवः किल वयं च तत्राभिसराम वामते यद्यर्थितामी विबुधा व्रजन्तिः तस्मिन् भगिन्यो मम भर्तृभिस्वगैर्ध्रुवं गमिष्यन्ति सुहृद्दिदृक्षवः अहं च तस्मिन् भवताभिकामये सहोपनीतं परिबर्हमर्हितुं तत्र श्वश्रूर्मेननु भर्तृसम्मिता मातृश्वश्रूक्लिन्न धियं च मातरं द्रक्ष्ये चिरोत्कण्ठमनामहर्षिभिः उन्नीयमानं च मृडात्वरध्वजम् त्वय्येतदाश्चर्यमजात्ममायया विनिर्मितं भाति गुणत्रयात्मकं तथाप्यहं योषिततत्त्वविच्यते धीनादिदृक्षे भव मे भवक्षितिम् पश्य प्रयान्धीरभवान्ययोषितोऽप्यलङ्कृताः कान्तसखा वरूथशः यासां व्रजद्भिषितिकण्ठमण्डितं नभो विमानैः कलहं स पाण्डुभिः कथं सुतायाः पितृगेह कौतुकं निशम्य देहः सुरवर्यनेङ्गते अनाहुता अप्यभियन्ति सौहृदं भर्तुर्गुरो देहकृतश्च केदनं तन्मे प्रसीदेतम् अमर्त्यवाञ्छितं कर्तुं भवान् कारुणिको बतार्हति त्वयात्मनो देहमदप्रचक्षुषा निरूपितामानुग्रहान् याचितः ऋषिरुवाच एवं गिरित्रः प्रिययाभिभाषितः प्रत्यभ्यदत्तप्रहसन् सुहृत्प्रियः संस्मारितो मर्मभितः कुवागिशोन् यानाह को विश्वसृजां समक्षतः श्रीभगवानुवाच त्वयोदितं शोभनमेव शोभने अनाहुता अप्यभियन्ति बन्धुषु ते यदि अनुत्पादितदोषदृष्टयो बलीयसानात्म्यमदेन मन्युना विद्यातपोवित्तवपूर्वयः कुलैः सतां गुणैः षड्भिरसत्तमेतरैः
स्मृतौ हतायां भृतमानधुर्दृशः स्तब्धा न पश्यन्ति हि धाम भूयसां नैतादृशानां स्वजनव्यपेक्षया गृहान् प्रतीयादनवस्थितात्मनां येभ्यागतान् वक्रधियाभिचक्षते आरोपितभ्रूभिरमर्शनाक्षिभिः ततारिभिर्नव्यतते शिलीमुखैः शेतेऽर्तिताङ्गो हृदयेन धूयता स्वानां यथा वक्रधियां दुरुक्तिभिः दिवानिशं तप्यति मर्मताडितः व्यक्तं त्वमुत्कृष्टगतेः प्रजापतेः प्रियात्मजानामसि सुब्रुसम्मता अतापि मानं न पितुः प्रपत्स्यसे मदाश्रयात् कः परितप्यते यतः पापश्यमानेन हृदातुरेन्द्रियः समृद्धिभिः पूरुषबुद्धिसाक्षिणाम् अकल्पयेषामधिरोढुमञ्जसा पदं परं द्वेष्टि यथासुराहरिं प्रत्युद्गमः प्रश्रयणाभिवादनं विधीयते साधुमितः सुमध्यमे प्राज्ञैः परस्मै पुरुषाय चेतसा गुहाशयायैव न देहमानिने सत्वं विशुद्धं वसुदेवशब्दितं यधीयते तत्र पुमान् अपावृतः सत्त्वे च तस्मिन् भगवान् वासुदेवो ह्यदोक्षजो मे नमसा विधीयते तत्ते निरीक्ष्यो न पितापि देहकृत् दक्षो मम द्वित्तदनुव्रताश्च ये यो विश्वसृत्यज्ञगतं वरोरुमाम् अनागसं दुर्वचसा करोतिरः यदि व्रजिष्यस्यतिहाय मद्वचो भद्रं भवत्या न ततो भविष्यति सम्भावितस्य स्वजनात् पराभवो यदा स सद्यो मरणाय कल्पते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे सतिरुद्रसंवादे तृतीयोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।